कुचेलनामा भवतः सतीर्त्यतां गतः स सान्दीपनिमन्दिरे द्विजः त्वदेकरागेण धनादिनिस्पृहो दिनानि निन्ये प्रशमि गृहाश्रमी समानशीलापि तदीयवल्लभा तथैव नो चित्तजयं समेयुषी कदाचिदूचे बतवृत्तिलब्धये रमापतिः किन्न सखा निषेव्यते इति ऋतोऽयं प्रियया क्षुधार्तया जुगुप्समानोऽपि धने मदावहे तदा त्वदालोकनकौतुकाद्ययौ वहन् पठान्ते पृथुकानुपायनं गतोऽयमाश्चर्यमहीं भवत्पुरीं गृहेषु शैब्या भवनं समेयिवान् प्रविश्य वैकुण्ठमिवापनिर्वृतिं तवाति सम्भावनया तु किं पुनः प्रपूजितं तं प्रियया च वीजितं करे गृहीत्वा कथयः पुरा कृतं यदिन्दनार्थं गुरुदारचौदितैरपर्तु वर्षं तदमर्षिकानने त्रपाजुषोऽस्मात् पृथुकं बलादत प्रगृह्य मुष्टौ सकृदाशिते त्वया कृतं कृतं नन्वियतेति सम्भ्रमात् रमा किलोपेत्यकरं रुरोधते भक्तेषु भक्तेन समानितस्त्वया पुरीं वसन्नेकनिशां महासुखं बताबरे द्रुद्रविणं विनाययौ विचित्ररूपस्तव कल्वनुग्रहः यदा ह्यचाचिष्यमदास्यदच्युतो वदामि भार्यां किमिति व्रजन्नसौ त्वदुक्तिलीलास्मिदमग्नदिः पुनः क्रमादपश्यन्मणिदीप्रमालयम् किं मार्गविभ्रंश इति भ्रमन् क्षणं गृहं प्रविष्टः सददर्श वल्लभां सखी परीतां मणिहेमभूषितां बुबोध च त्वत्करुणां महाद्भुतां सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरोमृतं ययौ त्वमेव मापूरितभक्तवाञ्छितो मरुत्पुराधीशहरस्व मे गदान् श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द आनन्दचिन्मयने शरणं श्रीचोट्टानिक्कर भगवती अम्मये शरणं नारायण अखिल गुरोर् भगवन् नमस्ते।